नो रात्रिपदं मापन्नाशयति सायं रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानो पविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देया यो यदि मोहात् नास्यति समापीयान् भवति सहस्रावर्तनात् यय्यङ्गाममधीते तद्दमनेन साधयेत् सवाग्मी भवति चतुर्थ्यामनश्चञ्जपति सविद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरुणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति समेधावान् भवति यो मोदकसहस्रेण यजति सवाञ्छितफलमवाप्नोति यस्साच्च समिद्भिर्यजति स सर्वल्लभते सर्वल्लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वादप्त्वा सिद्धमन्त्रो भवति महाविघ्नात्रमुच्यते महादोषात्रमुच्यते महापापात्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति स एवं वेद इत्युपनिषद भद्रङ्गरणे विशृणयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ भ्रातरग्निं भ्रातरिन्द्रं हवामहे भ्रातरमित्रावरुणा भ्रातरश्विना भ्रातरभगां भूषणं ब्रह्माणस्पतिं भ्रातः सोमावुतरुतरौ हुवेम भगामुग्रौ हुवेम वयं पुत्रमदि